तन्नाङ्गराजं प्रभाकाञ्चनाङ्गं काञ्चनाङ्गं जगद्भीतिसौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रा पवित्रम् भजे पामरं भावनी नित्यवासं भजे भालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाशताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादिक्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्थोरुजङ्गम् वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम् चल्लिद्वालघात्रं भ्रमच्चक्रवाळं कटोराट्टहासं प्रभिन्नाब्जिजाण्डम् महासिंहनादाद्विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणेभीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये खगानां घनानां सुरानाम च मार्गे नटन्तं रमन्तं हनुमन्तमीडे घनद्रन्तजाम्बारिदम्बोळिधारं घनद्रन्तनिर्धूतकालोग्रदन्तम् पदाघातपीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम् महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम् हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियाय सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधीस्ता प्रगप्तप्रभावः क्षद्रोणशैलस्य सारेण सेतुं विनाभु स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्य लङ्का विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्यो रुजङ्गस्तुतामर्त्यसङ्गः रमानाधरामक्षमानाधरामा अशोके सशोकां विहाय प्रहर्षम् वनान्तार्घानां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान्त्वमेव च जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतीपी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयालु महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृशे नित्यमेव प्रसीद प्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचादरात्रेऽपि मन्त्यः पठन्नस्नतोऽपि प्रमुक्ता गजालो सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गराजं प्रभाकाञ्चनाङ्गं काञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रा पवित्रम् भजे पामरं भावनी नित्यवासं भजे भालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाशताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादिक्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्तोरुजङ्गम् वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम् चल्लिद्वालघात्रं भ्रमच्चक्रवाळं कटोराट्टहासं प्रभिन्नाब्जिजाण्डम् महासिंहनादाद्विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् प्रणेभीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये खगानां घनानां सुरानाम च मार्गे नटन्तं रमन्तं हनुमन्तमीडे घनद्रन्तजाम्बारिदम्बोळिधारं घनद्रन्तनिर्धूतकालोग्रदन्तम् पदाघातपीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम् महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम् हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियाय सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधीस्ता प्रगप्तप्रभावः क्षद्रोणशैलस्य सारेण सेतुं विनाभु स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्यलङ्का विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्यो रुजङ्गस्तुतामर्त्यसङ्गः रमानाधरामक्षमानाधरामा अशोके सशोकां विहाय प्रहर्षम् वनान्तार्घानां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान्त्वमेव च जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतीपी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयालु महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृशे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तु नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचादरात्रेऽपि मन्त्यः पठन्नश्नतोऽपि प्रमुक्ता गजालो सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गराजं प्रभाकाञ्चनाङ्गं काञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रा पवित्रम् भजे पामरं भावनी निजवासं भजे भालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादिक्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्तोरुजङ्गम् वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतं चल्लिद्वालघात्रं भ्रमच्चक्रवाळं कटोराट्टहासं प्रभिन्नाब्जिजाण्डम् महासिंहनादाद्विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् प्रणेभीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये खगानां घनानां सुरानाम च मार्गे नटन्तं रमन्तं हनुमन्तमीडे घनद्रन्तजाम्बारिदम्बोळिधारं घनद्रन्तनिर्धूतकालोग्रदन्तम् पदाघातपीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम् महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम् हरत्यास्तुतापेदपद्मानुरक्तो तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियाय सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधीस्ता प्रगप्तप्रभावः सारेण सेतुं विनाभु स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्यलङ्का विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्यो रुजङ्गस्तुतामद्यसङ्गः रमानाधरामक्षमानाधरामा अशोके सशोकां विहाय प्रहर्षम् वनान्तार्घानां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान्त्वमेव च जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतीपी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयालु महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृशे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलायतु नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचादरात्रेऽपि मन्त्यः पठन्नश्नतोऽपि प्रमुक्ता गजालो सदा सर्वदा रामभक्तिं प्रयाति प्रसन्नाङ्गराजं प्रभा काञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रा पवित्रम् भजे पामरं भावनी नित्यवासं भजे भालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम् कृताभीलनादिक्षितिक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्तोरुजङ्गम् वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम् चल्लिद्वालघात्रं भ्रमच्चक्रवाळं कटोराट्टहासं प्रभिन्नाब्जिजाण्डम् महासिंहनादाद्विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये खानां घनानां सुरानाम च मार्गे नटन्तं रमन्तं हनूमन्तमीडे घनद्रन्तजाम्बारिदम्बोळिधारं घनध्रन्तनिर्धूतकालोग्रदन्तं पदाघातपीताब्धिभूताधिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम् महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम् हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठरामप्रियाय सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधीस्ता प्रगप्तप्रभावः क्षद्रोणशैलस्य सारेण सेतुं विनाभु स्वयं कः समर्थः कपीन्द्रः निरातङ्कमाविश्यलङ्का विशङ्को भवानेन सीतातिशोकापहारी समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्यो रुजङ्गस्तुतामर्त्यसङ्गः रमानाधरामक्षमानाधरामा अशोके सशोकां विहाय प्रहर्षम् वनान्तार्घानां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान्त्वमेव च जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतीपी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयालु महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य कथं ज्ञायते मातृशे नित्यमेव प्रसीदप्रभो वा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलायतु नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा पिङ्गलाय तु नमस्ते सदा रामभक्ताय तुभ्यम् हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचा मन्त्यह पिमन्त्यः पठन्नश्नतोऽपि प्रमुक्ता गजालो सदा सर्वदा रामभक्तिं प्रयाति